महागणपतिवेदपाठः स्तोत्रम्। श्रीकण्ठतनय श्रीश श्रीकर श्रीदलार्चित श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराज विभूषित भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। न शाष्टवाच्यनाशाय रोगाटविकुटारिणे गृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यमीप्सितार्थप्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं पशूनां पतये नमः। तटित्कोटिप्रतीकाशतनवे विश्वसाक्षिणे तपस्विद्यायिने तुभ्यं सेनानिभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मतां नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुमृडिकाय मीडुषे। महापातकसङ्गात तमहारणभयापह त्वदीयकृपया देव सर्वान् वयजामहे। नवार्णनिगमपादसम्पुटितां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भव गणाधिप।